वेदासोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। ॐ मंगलं गुरुदेवाय महनीय गुणात्मने सर्वलोकशरण्याय साधुरूपाय मंगलम्। मंगलं श्री कुरुक्षेत्र रणस्थोभिविहारिणे पार्थसारथिरूपाय वीराचार्याय मंगलम्। ओम श्री कृष्ण भगवान की जय। जय जय रमण गोविंद गोविंद। पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच भूतमूलमदस्य ब्रह्मस्य सम्प्राहुरव्ययं संदाख्यस्य वदामि यस्तं वेद स वेदविदो। देवभूता सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहेत्वैतानि संयाति वायुर्गन्धानि वासयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि पुण्यानं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यमन्यवस्थितं। यतन्तो व्यकृतात्मानो नैनं पश्यन्ति चेतसः। यच्चन्द्रमपि यच्चग्नौ तत्तेजो विद्धि मामकम्। उत्सामि सौख्यते सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च। वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। रूपाय मङ्गलम्। मङ्गलं श्री कुरुक्षेत्र रणस्थोदिनिवारिणे पार्थसारथिरूपाय गीताचार्याय मङ्गलम्। जय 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 रमण गोविंद गोविंद। षोडशोऽध्यायः दैवासुर सम्पद्विभागयोगः। वयं सत्स्यं सेति ज्ञानयोग व्यवस्थितिः। अहिंसा सत्यमक्रोधा त्यागस्यान्तिरपैसुनो। तेजक्षमाधृति शौचा महद्रुगुणातिमानिता। दम्भो दर्भोऽभिमानस्य क्रोधो पौरुषमेव च। दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता। बहुतो सर्गलोकेऽस्मिन् दैव आसुर एव च। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। असत्यमप्रतिष्ठन्ते जगदाहुरमेश्वरम्। वेदान्तरम् मत्प्रसाद आप्नोति शाश्वतं पदमव्ययम्। बुद्धियोगमुपाश्रित्य मच्चित्तसर्वं भव। अदचेतमहङ्कार न शोष्यति विनक्षसि। प्रकृत्यां नियोक्षसे। कर्तुं नेच्छसि यन्मोहात् गरिष्ठस्य वशोऽपि सः। राम
ధారయన్ సర్వభూతాని యంత్రారూఢాని మాయయా తదా కురు సర్వభూత్యతమం భూయః స్మృతి మే పరమం వచః విష్ణోసితేనుదమితే తతో వక్ష్యామి తే కథం మన్మనా భవ మద్భక్తో మధ్యాసి మాం నమస్కురు మామేవ శేషసి సత్యం తే ప్రతిజానే ప్రియస్మే మామేకం శరణం వ్రజ అహం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః నచమాయో భయస్థితాయ భక్తిం మయి పరాం తత్వా మామే వైష్యతి సంశయః భవితాన సమే తస్మాత్ ధన్యప్రియతోరో భువి జ్ఞానయజ్ఞేన తేనాహం విశ్వస్యామితి మే మతిః